आचार्यपवनोऽस्माकम् आचार्याणि च भारती देवो नारायण श्रीशः देवी मंगलदेवता हर शंभो महादेव विश्वेश अमरवल्लभ शिवशंकर सर्वात्मन् नीलकंठ नमोस्तुते। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणी नमोस्तुते। मंगलम भगवान विष्णु मंगलम मधुसूदनः मंगलम देवकी पुत्रः मंगलम गरुडध्वजः। वयं कर्नाटक राज्यात् समागताः, उडुपी क्षेत्रात् समागताः। उडुपी क्षेत्रं जगद्गुरु मध्वाचार्याणां मूलस्थानं। समग्र भारते भक्ति संदेशः जगद्गुरु मध्वाचार्यैः प्रसारितः। भक्ति मार्गे जातिभेदस्य अवकाशो नास्ति। कोऽपि दलितो वा भवेत्, ब्राह्मणो वा भवेत्, सर्वोऽपि भक्तिदीक्षां स्वीकर्तुम् अर्हः। यः भक्तः स एव श्रेष्ठः। श्रेष्ठतायां जातिः आधारो न, भक्तिरेव आधारः। सर्वेषामपि दलितमारभ्य ब्राह्मणपर्यन्तं सर्वेपि भक्तिदीक्षां स्वीकर्तुं समर्थाः। भक्ताः सर्वेपि समानाः। एवं मध्वाचार्याणां सन्देशः। हिंदू धर्मस्य कृते प्राचीनकालादारभ्य विरोधी शक्तिभिः पदे पदे हिंदू धर्मस्य हिंदू सन्यासिनां ऋषीणाम् अवहेलनम् आक्रमणं पदे पदे प्रवृत्तं। परन्तु तत्सर्वमपि प्रतिरुध्य निगृह्य हिंदू धर्मः इदानीमपि शक्तिशाली संवर्तते। तादृश परंपरा हिंदू धर्मस्य परंपरा। इदानीमपि विभिन्न भिन्न रूपेण तादृशः हिंदू विरोधी शक्तयः इदानीमपि प्रकटीभवन्ति। हमारा इदानीम् आनंदमयी माता अनेक वत्सरेभ्यः भक्ति प्रसारस्य हिंदू संस्कृते प्रसारस्य सामाजिक सेवायाः कार्यं बहुकालात् एतादृश आश्रमेण प्रवृत्तं वर्तते। परन्तु तत्र हिंदू धर्मस्य नाशो भवेत् इति दृष्ट्या तद्विरुद्ध विपरीत प्रचाराः इदानीं क्रियन्ते। हिंदू धर्म विरोधी शक्ति द्वारा हिंदू धर्मस्य सन्यासिनामपि अवहेलनार्थम् एकं कुचक्रम् एक विशिष्ट संघटनं द्वारा तादृश विरोधी कार्यं प्रवर्तते। तदानीम् अस्माभिः तूष्णीं न स्थातव्यम्। हिंदू धर्मस्य यत्र भारते यत्र कुत्रापि हिंदू धर्मस्य हिंदू सन्यासिनाञ्च अवहेलनं भविष्यति तदा सर्वैरपि हिंदू धर्म अनुयायिभिः सर्वैरपि सन्यासिभिः एकीभूय तस्य विरोधः कर्तव्यः इति अहम् अत्र विशेषतः घोषणां कुर्मः। हिंदू धर्मे विभिन्नाः संप्रदायाः सन्ति। द्वैत अद्वैत विशिष्ट अद्वैतादि विभिन्न संप्रदायाः सन्ति। विभिन्न संप्रदाय सद्भावेपि हिंदू सनातन हिंदू धर्मस्य रक्षणार्थं सर्वैरपि सन्यासिभिः सर्वैरपि शैवा वा भवन्तु वैष्णवा वा भवन्तु सर्वैरपि हिंदू धर्म अनुयायिभिः सनातन धर्मस्य रक्षणार्थं सर्वैरपि कटिबद्धैर्भाव्य। हिंदवः सोदराः सर्वे, हिंदवः सोदराः सर्वे, मम दीक्षा हिंदू रक्षा, मम धर्म मंत्रः समानता। हिंदवः सोदराः सर्वे, सब हिंदू सोदर ही। मम दीक्षा हिंदू रक्षा, मम मंत्रः समानता। समानता ही हमारा मंत्र ही, हिंदू रक्षा ही हमारी दीक्षा ही। अब सब हिंदू सोदर है। इसी घोषणा से हम हमारा संदेश को समाप्त करते हैं।